भजेऽहं भगवत्पादं भारतीयशिखामणिम् अद्वैतमैत्री सद्भावचेतनायाः प्रबोधकम् अष्टषष्टितमाचार्यं वन्दे शङ्कररूपिणं चन्द्रशेखरयोगीन्द्रं योगलिङ्गप्रपूजकं वरेण्यं वरदं शान्तं वदान्यं चन्द्रशेखरं वाग्मिनं वाग्यतं वन्द्यं विशिष्टाचारपालकं देवे देहे च देशे च भक्त्यारोग्यसुखप्रदं बुधपामर सेव्यन्तं श्रीजयेन्द्र नमाम्यहम् वृत्तवृत्तिप्रवृत्तीनां कारणं करणं निभुं गुरुं नौमि नताशेष नन्दनं नयकोविदं प्रजाविचारधर्मेषु नेतारं निपुणं निधिं वन्देऽहं शङ्कराचार्यं श्रीजयेन्द्र सरस्वतीं सितासितसरिद्रत्नमज्जनं मन्त्रवित्तमं दानचिन्तामणिं नौमि निश्चिन्तं नीतिकोकिलं सरस्वती गर्भरत्नं सुवर्णं साहसप्रियं लक्ष्मीवत्सं लोलहासं नौमि तं दीनवत्सलं गतिं भारतदेशस्य मतिं भारतजीविनां वन्दे यतिं साधकानां पतिमद्वैतदर्शिनाम् गतिं भारतदेशस्य मतिं भारतजीविनां वन्दे यतिं साधकानां पतिमद्वैतदर्शिनाम् इति श्रीशङ्करविजयेन्द्रसरस्वती शङ्कराचार्यस्वामिभिः विरचित श्रीजयेन्द्रसरस्वती श्लोकमालिका. బాగుంది చాలా బాగుంది.